शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रखण्डैति कुसुमाण्डैति चतुर्थकं पञ्चमस्कन्दमादैति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिता उक्तान्यतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोर्णि विषमे दुर्गमे चैव भयार्था शरणं गता नति संजायते किञ्चिद शुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं न हि यस्तु भक्त्या श्रुतान्यूनं तेषां वृद्धिं प्रजायते ये त्वं स्मरन्ति देवेशि रक्षसि तान् संशय प्रीतसंस्था तु चामुण्डा वराही महिषासना ऐन्द्रिगज समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कुमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपाधरा देवी ईश्वरी वृषवाहना ब्राह्म्यंस समारूढा सर्वाभरणभूषिता इति ता मातर सर्वा सर्वयोग समन्विता नानाभरण सौभाग्या नानारत्नं वशोभिता दृश्यन्ते रथमारूढा दिव्यक्रोध समाकुला शङ्खं चक्रं गदां सगतिं हलं च मुसलायुधं खेटकं तमरं चैव परशुं पाशमी।